वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थराष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यये प्रकरणम् अवीयभाव प्रकरणं च समाश्रित्य एतत् दशमं पत्रं प्रवर्तते। तत्र स्त्रीप्रत्यये प्रकरणे क्रीतात् करणपूर्वात् इत्यारभ्य सूत्रचतुष्टय विचारः अद्यतने पाठे क्रियते। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, क्रीतात् करणपूर्वात् इति सूत्रार्थविचारः, क्तादल्पाख्यायाम् इति सूत्रार्थविचारः, बहुव्रीहेश्चान्तोदात्तात् सूत्रार्थविचारः, अस्वाङ्गपूर्वपदाद्वा इति सूत्रार्थविचारः, अन्ते पाठस्य सारः इति। अतीते पाठे बह्वादिभ्यश्च इति सूत्रार्थः विचारितः। बहुशब्दस्य गुणवचनत्वा अभावेन ओतो गुणवचनादिसूत्रेण ङीष्प्रत्यये असिद्धे सति अनेन सूत्रेण ङीष् विधानार्थं बहुशब्दस्य गणे पाठः कृतः इति निरूपितं। ततः पुंयोगादाख्यायाम् इति सूत्रार्थविचार अवसरे पुंयोगशब्देन दाम्पत्यरूपसम्बन्धेव गृह्यते इति प्रतिपादितं। तदनन्तरम् इन्द्रवर्ण इत्यादि सूत्रार्थविचारः विहितः। तदवसरे हिमारण्योर्महत्त्वे इत्यादीनां वार्तिकानां विचारोऽपि महता विस्तरेण कृतः। इत्थं तत्र सूत्रत्रयविचारः सम्पन्नः अतीते पाठे। अन्ते सर्वेषामपि पठितानाम् अंशानां सङ्ग्रहरूपेण प्रतिपादनमपि तत्र कृतं वर्तते। अस्मिन् पाठे अद्य क्रीतात् करणपूर्वात् इति सूत्रार्थविचारः भविष्यति। आदौ तत्र गतिकारकोपदानां कृद्भिः सह समासवचनं प्राग्सुबुत्पत्तिः इति परिभाषायाः अनित्यत्वं कैश्चिदुक्तं तन्निराक्रियते नागेशोपाध्यायैः। ततः क्तादल्पाख्यायाम् इति सूत्रार्थविचारः। तदवसरे कृद्ग्रहणे गतिकारकपूर्वसहगणपरिभाषायाः स्वीकारः इत्यंशम् आश्रित्यापि विचारः प्रचलिष्यति। ततः तृतीयं सूत्रं बहुव्रीहेश्चान्तोदात्तात् सूत्रार्थविचारः। तत्र वार्तिकद्वयविचारः करिष्यते। ततः अस्वाङ्गपूर्वपदाद्वा इति चतुर्थस्य सूत्रस्य व्याख्यानं। तत्र स्वाङ्गसमुदायः स्वाङ्गं न भवति इति भाष्यप्रामाण्येन निरूपयिष्यते। आदौ क्रीतात् करणपूर्वात् इति सूत्रस्य लघुव्याख्यानं। क्रीतात् करणपूर्वात् इति पदविभागः द्विपदं सूत्रमिदम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 50तमं सूत्रमिदं क्रीतात् करणपूर्वात्। अत्र ज्ञाप्रातिपदिकात् स्त्रियां ततः अनुपसर्जनात् इति सूत्रत्रयम् अधिक्रियते। अजाद्यतश्तापिति सूत्रात् अतः इति पदम् अनवर्तते। अन्यतो ङीष् इत्यस्मात् सूत्रात् ङीष् इति पदम् अनवर्तते। वोतो गणवचनात् इत्यस्मात् वा इति च अनवर्तते। तदन्तविधिरत्र स्वीक्रियते। तेन क्रीतान्तात् अदन्तात् वा ङीष् स्यात् इति सूत्रार्थः भवति। यथा वस्त्रक्रीत इति शब्दः वर्तते, क्रीत शब्दः अत्र अन्ते वर्तते। एतावता क्रीतान्तात् यत्र क्रीतशब्दः अन्ते वर्तते इत्युक्ते वस्त्रक्रीता इत्यत्र अन्ते वर्तते इति हेतोः क्रीतान्तात् किञ्च अदन्तमिदं भवति प्रातिपदिकम्। अतः क्रीतान्तात् अदन्तात् विकल्पेन सूत्रेण ङीष् प्रत्यये कृते वस्त्रक्रीत ई यजिभं सूत्रेण भसंज्ञाम् आश्रित्य यस्य इति सूत्रेण क्रीत इत्यत्र अन्त्यस्य अकारस्य लोपे सति वस्त्रक्रीत ई पक्षे ङीषभावपक्षे टा प्रत्यये सति वस्त्रक्रीत इति भवति। अनन्तरं साधकतमं करणम् इति अत्र क्रीतात् करणपूर्वात्। करणं नाम किमित्युक्ते व्याकरणशास्त्रीयं करणं। यतोहि करणशब्दस्य क्रिया इति अर्थेऽपि प्रयोगः वर्तते। अतः क्वचित् द्रव्यम् इत्यर्थोऽपि वर्तते। प्रकृते तथा नास्ति। करणं नाम साधकतमं करणम् इति वैयाकरणानां करणसंज्ञा अत्र स्वीक्रियते। अनन्तरं वस्त्रक्रीति इत्यत्र वस्त्रेण क्रीता इत्यस्मिन् अर्थे कर्तृकरणे कृता बहुळम् इति सूत्रेण तृतीया तत्पुरुषसमासः अत्र कृतः। एवं स्थिते इदं सूत्रं क्वचिन् न प्रवर्तते। यथा धनेन क्रीता इति वर्तते।
क्रीतशब्दः अन्ते वर्तते। धनेन क्रीता धनक्रीता इत्येव भवति, धनक्रीति इति न भवति। अत्र वस्तुतः क्रीतशब्दान्तः वर्तते, वस्त्रक्रीत इति क्रीतान्तः, अत्रापि धनेन क्रीता तृतीया तत्पुरुष एव समासे भवति धनक्रीता इति, किन्तु अत्र ङेश् न भवति, किन्तु तावदेव। कुतः? क्वचिन्न, क्वचित् किमर्थन्न इति तु अग्रे विचारयिष्यते। क्रीतात् शेखरकाराः करणादिति वक्तव्ये पूर्वग्रहणात् अनुवृत्तप्रातिपदिकरूप अन्यपदार्थे अवयववाचपूर्वशब्देन बहुव्रीहिः तेन वस्त्रेण क्रीता इति वाक्येन अत इति च अनुवर्तते। करणे किं? सुक्रीता धनक्रीतेति। कर्तृकरणे कृता बहुळम् इत्यत्र बहुळग्रहणेन गतिकारकोपदानाम् इत्यस्य अनित्यत्वात् अत्र सुबुत्पत्त्यनन्तरमेव समास इति भावः। इदम् उपपदमतिङ् इति सूत्रे कयटे स्पष्टम्। अयम् अजादिषु इत्यन्ये। एवञ्च गति इत्यादेरनित्यत्वे नमानम् इति तदाशयः। अत एव एतत् कर्तृकरणे इति सूत्रे बहुळग्रहणफलत्वेन भाष्येनोक्तम्। अम्बाम्ब इति सूत्रे गवादिग्रहणं तु नियमार्थं। तेन हृदि स्थः इत्यादौ षत्वं नेति दिक् इति उपाध्यायस्य पङ्क्तयः। अत्र क्रीतात् करणपूर्वात् इति सूत्रे पूर्वशब्दः अस्ति। पूर्वशब्दः व्यवस्थावाची। करणं पूर्वं यस्मात् इति तत्र विग्रहः करणपूर्वात् इत्यत्र। तदा पूर्वग्रहणम् अनर्थकम्। यदा व्यवस्थावाची भवति पूर्वग्रहणस्य आवश्यकता नास्ति। क्रीतात् करणात् तावदेव उच्यताम्। तस्मादित्युत्तरस्वरभाषया नाम क्रीतात् करणात् परः इत्येवं रीत्या तत्र भवति इति। अतः अत्र अवयववाची पूर्वशब्दः। अतः व्यवस्थावाची स्वीक्रियते च अयं दोषः अस्ति। अतः नायं व्यवस्थावाची पूर्वशब्दोऽत्र, किन्तु अवयववाची स्वीकरणीयः। तथा च करणं पूर्वं यस्मादिति बहुव्रीहि समासः क्रियते तत्रैव ऐङेश् प्रत्ययः क्रियते। तेन वस्त्रेण क्रीता इति व्यस्ते न। पश्यन्तु, अवयववाची पूर्वशब्दः इत्युक्तम्। अवयववाची नाम कस्य अवयवः चेत् समासस्य अवयववाची इत्यर्थः। अतः अत्र वस्त्रेण क्रीता इत्यत्र क्रीत इति शब्दस्य वस्त्रे अवयवः नैव भवति। कुतः इत्युक्ते व्यस्तोऽयं प्रयोगः। अतः अत्र ङीष् प्रत्ययः न भवति। वस्त्रेण क्रीता इति व्यस्ते ङीष् नास्ति। करणे इति कथनेन सुक्रीता, यद्यपि क्रीत इति क्तान्तः वर्तते, किन्तु सु इति शब्दः यः वर्तते उपसर्गोऽयं नात्र करणवाचकशब्दः अत्र वर्तते इति हेतोः नात्र ङीष्, तेन टाभयव सुक्रीत। धनक्रीता इत्यत्र णङीष्। कुतः? अत्र जावृते इतारभ्य किञ्चित् जावृते विलोक्यताम्। क्वचिन्न धनेन क्रीता धनक्रीता इति कौमुदी। धनक्रीता इत्यत्र ङीष् नास्ति। कुतः इति विचार्यते। अत्र कर्तृकरणे कृता बहुळमिति सूत्रे बहुळग्रहणेन अत्र ङीष् न भवति इति केचन वदन्ति। तेषाम् आशयः कः इत्युक्ते धन टा क्रीत इति स्थिते कार्यद्वयं प्राप्नोति। किं तत्? समासः प्राप्नोति, एवं तत्र सुबुत्पत्तिश्च। क्रीता गतिकारकोपदानां कृद्भिः सह समासुजं प्राक् सुबुत्पत्तेः इत्युक्तत्वात् गतिकारक उपपदानाम्, अत्र कारक उपपदं वर्तते धन, समासोचनं प्राक् सुबुत्पत्तेः प्रागेव भवति इति चेत् अवश्यमत्र स्यात्। सा परिभाषा अनित्या। तेन सुबुत्पत्तेः परमेव समासो भवति। आदौ सुबुत्पत्त्यनन्तरं समासः भवति। तेन अन्तरङ्गत्वात् टा प्रत्यये सति नाम धनक्रीता इति यदा जातम् अदन्तत्वं नास्ति। अस्माभिः पूर्वमुक्तम् अत्र अतः इत्यनुवर्तते इति। यदा टा प्रत्ययः क्रियते अयम् आकारान्ते भवति, अदन्तशब्दः न भवति इति हेतोः न ङीष् इति केचिद् वदन्ति।
अतः धनक्रीता इत्यत्र ङीष् कुतो नास्ति इत्युक्ते ते एवं रीत्या वदन्ति बहुलग्रहणेन नाम कर्तृगणे कृतवणसूत्रे बहुलग्रहणेन घटिकारकोपदानाङ्गर्भिः सह समासं प्रागसोत्पत्ति इति परिभाषा अनित्यत्वं भवति तेन समुत्पत्तेः परमेव समासो भवति तत्र समासे कृते सति किं टाप् कर्तव्यः उत ङीष् वा इत्युक्ते अन्तर्गत्वा टाप् प्रत्ययः क्रियते टाप् प्रत्ययः यदा क्रियते दीर्घ आकारान्तः वर्तते अदन्तत्वाभावात् ङीष् न भवति इति केचन वदन्ति एवं स्थिते नागेशोपाध्यायाः इत्थं प्रतिपादयन्ति गतिकारकोपदानां कृद्भिः सह समासोचनं प्रागसोत्पत्ति इति परिभाषा अनित्यत्वे किमपि प्रमाणं नास्ति यद्यपि कर्तृकरणे कृता बहुलमिदसूत्रे बहुलग्रहणेन अस्याः परिभाषा अनित्यत्वम् इति कैश्चिदुक्तं किन्तु तस्याः परिभाषायाः अनित्यत्वं तत्र भाष्ये नोक्तम् भाष्यकारैः अनुक्तम् अनित्यत्वं भवता उच्यते नात्र अस्माभिः स्वीक्रियते तर्हि धनक्रीता इत्यत्र परिभाषायाः अनित्यत्वम् आश्रित्य ङीष् वारितः टाप् साधितः भवद्भिः कथं तत्र ङीष् वार्यते इति चेत् अजादिगणे पाठात् टाप् धनक्रीता शब्दः अजादिगणे पठितः अजाद्यदष्टाप् सूत्रेण तत्र अजादिगणे पठितत्वात् टाप् इत्येव वक्तव्यं न तु परिभाषा अनित्यत्वम् आश्रित्य अत्र प्रश्नः भोः परिभाषायाः अनित्यत्वे मम प्रमाणं वर्तते किं प्रमाणम् इति चेत् अम्बाम्ब इत्यादि सूत्रं वर्तते शब्दविधायकं सूत्रम् अस्मिन् सूत्रे गवादिग्रहणं मानं कस्मिन् अंशे मानं भवति गतिकारकोपपदानां कृद्भिः सह समासोचनं प्रागसोत्पत्ति इति परिभाषायाः अनित्यत्वे किं मानम् इति चेत् अम्बाम्ब गोभूमि इत्यादि सूत्रे गवादिग्रहणं मानम् अन्यथा गोष्ठ इत्यत्र षत्वं विधातव्यं सुबुत्पत्तेः प्राक् नाम गवि तिष्ठति इति गोसुपिस्थः इति सुबुत्पत्तेः प्राक् समासे सति नाम गोस्थ सुबुत्पत्तेः प्रागेव समासे सति समासत्वात् प्रातिपदिकत्वं लुग्सति पदत्वं सात्पदाद्योः इति निषेधः न भवति कुतः न भवति सुबुत्पत्तेः प्राक् समासः क्रियते चेत् सुबुत्पत्तेः अनन्तरं क्रियते चेत् अवश्यं सात्पदाद्योः इति निषेधः स्यात् निषेधो नास्ति आदेशप्रत्ययः यदा निषेधो नास्ति आदेशप्रत्ययसूत्रेण गोष्ठः इत्यत्र षत्वं सिद्ध्यति एवं सिद्धे सति गोष्ठः इत्यादिषु षत्वविधानार्थं गवादिग्रहणं कृतं सूत्रे तत् व्यर्थं व्यर्थं सत् किं ज्ञापयति इत्युक्ते परिभाषायाः नित्यत्वं ज्ञापयति यदा परिभाषा नित्या भवति सुबुत्पत्तेः पूर्वमिति नास्ति सुबुत्पत्तेरनन्तरं भवति यदा सुबुत्पत्तिरनन्तरम् आदौ सुबुत्पत्तिर्भवति यादौ यदा सुबुत्पत्तिः पदत्वं भवति यदा पदत्वं तर्हि सात्पदादिसूत्रेण तत्र निषेधः प्राप्नोति तत् सिद्ध्यर्थमिदम् इति तेषाम् आशयः समाधानमुच्यते भोः भवदुक्तं सत्यं गवादिग्रहणम् अत्र व्यर्थं व्यर्थं सत् नियमाय भवति नाम आदेशप्रत्ययसूत्रेण षत्वे सिद्धे सति पुनः गवादीनां ग्रहणं नियमार्थं भवति कथं नियमः उत्तरपदस्थस्य सकारस्य यदि षत्वं स्यात् तर्हि एभ्य एव नाम गवादिभ्य एव अन्यत्र न भवति अतएव हृदि स्थः इति वर्तते हृदि पूर्वपदं स्था उत्तरपदम् इदानीं वस्तुतः भौतिकरीत्या षत्वं स्यात् किन्तु अस्माभिः नियमः कथं कृतः उत्तरपदस्थस्य सकारस्य यदि षत्वं तर्हि एभ्येव इति गवादिभ्यः परस्यैव सकारस्य अत्र हृद् शब्दस्तु गवादिषु नास्ति इति हेतोः इदं षत्वं तत् न प्रवर्तते अतः हृदिस्था इत्येव रूपं भवति अतः गतिकारकोपदानाम् इत्यादि परिभाषा अनित्या इति वक्तुं न शक्यते एतावत् इदं सूत्रं सम्पन्नम् अनन्तरं क्तादल्पाख्यायाम् इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे एकपञ्चाशत्तमं सूत्रमिदं क्तादल्पाख्यायां क्तात् अल्पाख्यायाम् इति पदविभागः द्विपदं सूत्रमिदम् अल्पस्य आख्या अल्पाख्या तस्याम् अल्पाख्यायां
या प्रातिपदिकात् स्त्रियाम् अनुपसर्ज्यासूत्रत्रयम् अधिक्रियते। एवम् अजादष्टापि सूत्रात् अतः इति पदम् अन्यतोऽङीषु सूत्रात् ङीषु इति पदम् अनुवर्तते। क्रीतात् करणपूर्वात् सूत्रञ्च अनुवर्तते। तथा च करणादेः क्तान्तात् ङीष् स्यात् अल्पत्वे द्योत्ये इति अर्थः। उदाहरणम् अभ्रलिप्ति द्यौः लिप्त अभ्रलिप्त अभ्रेण लिप्त। एतावत् अभ्रेण लिप्त इत्युक्ते करणवाचकं पदम् अभ्र इति आदौ वर्तते, पूर्वं वर्तते। लिप्त इति क्तान्तः अस्ति। अतः अनेन सूत्रेण अल्पत्वं नाम अभ्रेण लिप्त किञ्चित् अभ्रेण लिप्ता द्यौः इत्यस्मिन् अर्थे अनेन सूत्रेण ङीष् प्रत्यये कृते सति अभ्रलिप्ति द्यौः। अत्र वस्तुतः प्रत्ययग्रहणे यस्मात् सवितः तदादेश तदन्तसजग्रहणविर्भाषानुसारेण लिप्त इति शब्दः एव क्तान्तः। अभ्रलिप्त इति क्तान्तः नैव भवति, किन्तु कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा। कृद्ग्रहणे इत्युक्ते कृदन्तशब्दस्य ग्रहणे तस्मात् पूर्वं गतिसंज्ञको वा कारकसंज्ञको वा शब्दः अस्ति चेत् तस्यापि कृदन्तत्वेन ग्रहणम् इति परिभाषामाश्रित्य लिप्तशब्दः यथा कृदन्तो भवति अभ्रलिप्तोऽपि कृदन्तः भवति इति हेतोः अत्र क्तान्तत्वमादाय अनेन सूत्रेण ङीष् प्रत्ययः सिद्ध्यति। एवं स्थिते इदं सूत्रं कुत्र प्रवर्तते इत्युक्ते अल्पाख्यायाम् इत्युक्तम्। तेन चन्द्रलिप्ता अङ्गना इत्यत्र चन्द्रेण लिप्तम् अङ्गं यस्याः श्रम सम्पूर्णतया तत्र चन्द्रेण अङ्गस्य लेपनं जातम्। अल्पाख्यत्वम् अत्र नास्ति इति हेतोः अत्र ङीष् न भवति, किन्तु टाभेव चन्द्रलिप्ता इत्येव तत्र रूपम्। शेखरकारः अभ्रलिप्ति इति कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति विशिष्टस्य क्तान्तत्वम्। अल्पाख्यायाम् इति समुदायोपाधिः। अल्पत्वं करणगतं क्रियागतं वा इति। पूर्वमुक्तं कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणे परिभाषया यथा लिप्तशब्दः क्तान्तः भवति अभ्रलिप्तशब्दोऽपि क्तान्तः भवति, तेन ङीष् प्रत्ययः सिद्ध्यति इति। सम्प्रति अल्पाख्यायाम् इति वर्तते। समुदायस्य विशेषणमिदं न तु केवलं क्तान्तस्य। अत्र प्रश्नः करणगतत्वे कथं समुदायविशेषणत्वं। सूत्रं कथं वर्तते, करणगतत्वं वर्तते। समाधानम् उच्यते अल्पत्वं करणगतं क्रियागतं वा भवतु तदल्पत्वे सति, नाम करणगताल्पत्वे सति अथवा क्रियागताल्पत्वे सति तद्विलेपनस्यापि अल्पत्वम् अवश्यं भावी। समुदायस्यापि तत्र विशेषणं भवितुमर्हति। अतः समुदायोपाधित्वम् अक्षतम्। एतावत् समुदायोपाधित्वं न वर्तते। अभ्रलिप्ति इत्यत्र ङीष् प्रत्ययः सिद्धो नास्ति किञ्चित् बाधकं भवतु। नाम अल्पाख्यायान्नम् अभ्रलिप्त्यत्र कः अर्थः इत्युक्ते ईषत् अभ्रेण लिप्ता इत्यर्थः। द्यौः आकाशं कथं वर्तते इत्युक्ते ईषदभ्रेण लिप्ता, नाम कश्चन आकाशं दृष्ट्वा वदति अभ्रलिप्ति द्यौः। कोऽर्थः नाम वृष्टेः सम्भवः अस्ति इति तस्य प्रतिपादनम्। अनन्तरं बहुव्रीहेः श्चान्तोदात्तात् सूत्रस्य लघुव्याख्यानमादौ क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 52तमं सूत्रमिदं बहुव्रीहेः श्चान्तोदात्तात्। बहुव्रीहेः च अन्तोदात्तात् त्रिपदं सूत्रमिदं ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनादि अधिकारत्रयमत्र भवति। अजातिष्ठावसूत्रात् अधैति पदं वर्तते। अन्यतो ङीषु सूत्रात् ङीष् इति पदमनुवर्तते। क्तादल्पाख्यामिति सूत्रात् क्तादिति अनुवर्तते इति। तथा च एवं सूत्रार्थः बहुव्रीहेः क्तान्तात् अन्तोदात्तात् अदन्तात् ङीष् स्यात्। यथा ऊरुभिन्नी इति, ऊरुभिन्न इति। अत्र भिन्नौ ऊरू यस्याः सा इत्यस्मिन् अर्थे आदौ अयं बहुव्रीहि समासो वर्तते। भिन्न इति भिदर्विदारण इत्यस्मात् धातोः निष्ठाय सूत्रेण क्तप्रत्यये कृते सति भिदत अर्धाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण प्रत्ययस्य निष्ठा प्रत्ययस्य तकारस्य स्थाने नकारादेशे सति भिद न
अनेनैव सूत्रेण अर्धाभ्याम् इत्यादिसूत्रेण धातुघटकस्य दकारस्य विस्तरण नकारादेशस्य कृते भिन्न न भिन्न एतावत् किं जातम् ऊरुभिन्न इति शब्दः बहुव्रीहौ वर्तते क्तान्तं वर्तते अदन्तञ्च वर्तते इति हेतोः अने सूत्रेण प्रत्यये कृते सति ऊरुभिन्न ई यस्य चकारलोपे ऊरुभिन्नी इति एवं स्थिते इदं सूत्रं सर्वत्र न प्रवर्तते कथनार्थं वार्तिककारयुक्तं जातिपूर्वादिति वक्तव्यं तान्तम् उत्तरपदं सत्यं पूर्वपदं किं भवेत् इत्युक्ते जातिवाचकमेव पदं भवेत् ऊरु इति जातिवाचकः शब्दः तत्र भवति बहुकृता कृत इति क्तान्तः अनन्तरं बहुव्रीहि समासः अत्र अदन्तञ्च वर्तते किन्तु बहु इति शब्दः जातिवाचकः नास्ति इति हेतोः अत्र न प्रवर्तते नाम बहूनि कृतानि यस्यां सा बहुव्रीहि वर्तते क्तान्तः वर्तते अदन्तश्च वर्तते किन्तु बहु इति शब्दः जातिवाचकः नास्ति इति हेतोः अत्र निषेधः भवति किन्तु तावेव बहुकृता अनन्तरं वार्तिकं जातान्तान् दन्तजाता इति जाताः दन्ताः यस्याः सा इत्यस्मिन् अर्थे भवतु अत्र वस्तुतः जातशब्दस्य निष्ठयसूत्रेण पूर्णिपातः प्राप्तः किन्तु जातकालसुखादिभ्यः परावक्तव्य इत्यनुसारेण तत्र परिणिपातो भवति दन्तजात बहुव्रीहि समासः वर्तते अकारान्तः वर्तते क्तान्तश्च वर्तते हेतोः जनीप्रादुर्भव इत्यस्मात् क्तप्रत्ययः कृतः इति हेतोः अत्र वस्तुतः सूत्रेण ङीष् प्रत्ययः प्राप्तः वार्तिकनिषेधः क्रियते जातशब्दः यत्र अन्ते अस्ति तत्र तु न तेन अजातष्टावसूत्रेण टा प्रत्ययो भवति दन्तजाता इति अनन्तरं वार्तिकं भवति पाणिगृहीति भार्यायाम् इति नाम पाणिगृहीत इति शब्दः वर्तते अत्र भार्यायामेव अर्थे ङीष् प्रत्ययः भवति इति नियमः क्रियते वार्तिकारैः नाम गृहीतः पाणिः यस्याः सा इत्यस्मिन् अर्थे पाणिगृहीति भार्यायां पाणिगृहीता अन्या यदि अन्यस्याः स्त्रियाः पाणिः गृह्यते चेत् सा स्त्री भवति पाणिगृहीता तत्र टा भार्यायामेव ङीष् प्रतिविधानार्थम् इदं वार्तिकं नियमार्थं भवति अत्र शेखरकारः क्तान्तादिति क्तान्तान्तादित्यर्थः नाम प्रत्ययग्रहणविर्भाषालब्धः लब्धक्तान्तेन प्रातिपदिकस्य विशेषणम् ऊरुभिन्नि इति जातिकालसुखादिभ्यः परा निष्ठा इति भिन्नशब्दस्य परिणिपातः पाणिगृहीति इति अग्निसाक्षकतया गृहीतपाणिका इत्यर्थः भाष्ये तु पाणिगृहीत्यादीनां विशेषे इत्युक्तं मूले क्तान्तात् इत्युक्तम् अत्र वस्तुतः तदन्तविधिद्वयं वर्तते यथा ऊरुभिन्न भिन्न इति क्तान्तम् ऊर्भिन्न इति क्तान्तान्तम् इति हेतोः अत्र एकः तदन्तविधिस्तु प्रत्ययग्रहणविर्भाषा लब्धः द्वितीयः तदन्तविधिस्तु येन सूत्रेण तदन्तरो लब्ध इति हेतोः तदन्तविधिद्वयम् अत्र स्वीक्रियते एवं स्थिते अत्र भिन्नौ ऊरू यस्याः इत्यस्मिन् अर्थे भिन्नोरु इति भवेत् निष्ठा इति सूत्रेण पूर्णिपातः प्राप्तः किन्तु जातिकालसुखादिभ्यः परा निष्ठा वक्तव्या जातिवाचकः शब्दो वा कालवाचको वा सुखादिगणपठितो वा शब्दः पूर्वमस्ति चेत् तदानीं निष्ठान्तस्य परप्रयोगः कर्तव्यः इति अत्र ऊर्भिन्न इत्यत्र भिन्नशब्दस्य क्तान्तत्वेपि निष्ठान्तत्वेपि परिणिपाते भवति अनन्तरं पाणिगृहीति भार्यायाम् इत्यत्र पाणिः गृहीतः यस्याः सा अत्र सूत्रेण ङीष् प्रत्ययः प्राप्तः किन्तु सिद्धः सः नियम्यते नाम भार्यायामेव अर्थे इति यस्याः पाणिः अग्निसाक्षिकतया गृह्यते सा इत्यस्मिन् अर्थे ङीष् प्रत्ययो भवति कौतुकादिना यस्याः दास्यादेः पाणिः गृहीता चेत् सा पाणिगृहीता इति टावेव तत्र भवति न ङीष् अत्र अमरसिंहः पत्री पाणिगृहीती च द्वितीया सहधर्मिणी अतः पत्री इत्यस्मिन् अर्थे एव पाणिगृहीती इति ङीष् प्रत्ययः सिद्ध्यति इत्यत्र कोशग्रन्थोऽपि प्रमाणम् अनन्तरम् अस्वाङ्गपूर्वपदाद्वा इति सूत्रस्य लघुव्याख्यानम्
अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे सूत्रमिदम् अस्वाङ्गपूर्वपदाद्वा इति। अत्र पूर्ववत् ज्ञाप्रातिपदिकात् स्त्रियां तथा अनुपसर्जनात् अधिकारत्रयं भवति। अजादष्टाप् सूत्रात् अतः इति पदमनुवर्तते, अन्यदोङेष् सूत्रात् ङीष् पदमनुवर्तते, एवं क्तादल्पाख्यायितसूत्र क्तात् इति च पदम् अनुवर्तते। बहुव्रीहेः शान्तोदात् सम्पूर्णं सूत्रम् अनुवर्तते। तथा च अस्वाङ्गपूर्वपदात् बहुव्रीहेः क्तान्तात् वा ङीष् स्यात् इति सूत्रार्थः लभ्यते। अत्र बहुव्रीहेश्चान्तोदात्तादिति सूत्रेण नित्यं प्राप्तस्य ङीषः अपवादत्वेन अनेन सूत्रेण विकल्पतया ङीष् प्रत्ययः विधीयते। यथा सुरापीति सुरापीता, पीता सुरा यया सा। अत्रापि पूर्वत् वस्तुतः निष्ठा इति सूत्रेण पीतशब्दस्य निष्ठान्तत्वात् पूर्वनिपातः कर्तव्यः, किन्तु जातिकालसुखादिभ्यः परानिष्ठा वक्तव्ये तत् अपवादवार्तिकानुसारेण पीतशब्दस्य परिनिपाते कृते सति सुरापीत। पूर्वमुक्तया रीत्या अयं बहुव्रीहि समासः वर्तते, अन्तोदात्तः वर्तते, एवं क्तान्तम् उत्तरपदं वर्तते हेतोः, अदन्तं च वर्तते हेतोः, अनेन सूत्रेण विकल्पेन ङीष् प्रत्यये कृते सति सुरापीति। तदभावे टाप्रत्ययस्य सुरापीता। वस्त्रच्छन्नस्तु अनुदात्तान्तः अतः नेदं वस्त्रच्छन्ना इति वर्तते। अत्रापि वस्त्रं छन्नं वस्त्रच्छन्ने बहुव्रीहि समासः वर्तते, अदन्तः वर्तते, क्तान्तं वर्तते, किन्तु अनुदात्तान्तः अयम् अस्माभिः किमुक्तम् अन्त उदात्तः यत्र भवति अयम् अनुदात्तान्तः अस्ति इति हेतोः नात्र ङीष् प्रत्ययः भवति। शेखरकाराः अस्वाङ्गपूर्व न स्वाङ्गम् अस्वाङ्गं पूर्वञ्च तत्पदञ्च पूर्वपदं पुनः कर्मधारयः अस्वाङ्गभूतात् पूर्वपदात् परं यत् क्तान्तं तदन्त बहुव्रीहेरित्यर्थः। उत्तरसूत्रे भाष्ये कल्याणपाणिपादा इत्यादौ तत्प्रवृत्तिवारणाय तत्रेतदनुवर्त्य कर्मधारयस्य आश्रयणेनापि तथैव औचित्यात्। तत्र यदुपसर्जनं पाणिपादमिति समुदायः न स स्वाङ्गं स्वाङ्गसमुदायश्च न स्वाङ्गशब्देन गृह्यते। यच्च स्वाङ्गं पादयति न तद् अस्वाङ्गपूर्वपदात् परम् इत्युक्तम्। एवञ्च करमुखी इत्याद्यसाद्वेव। आदौ अस्वाङ्गपूर्वपद इत्यत्र न स्वाङ्गम् अस्वाङ्गम् इति नैतत्पुरुषः क्रियते। अनन्तरं पूर्वञ्च तत्पदञ्च पूर्वपदम् अस्वाङ्गञ्च तत्पूर्वपदञ्च अस्वाङ्गपूर्वपदम्। एतद् किं जातमत्र नैतत्पुरुषगर्भित कर्मधारय द्वितय समासः नौ द्वौ कर्मधारय समासो स्तः इति। अस्वाङ्गभूतात् पूर्वपदात् परं यत् क्तान्तं तदन्त बहुव्रीहेः ङीष् वा सुरापीति सुरापीता। सुरा न स्वाङ्गं भवति पूर्वपदञ्च। अत्र किं जातं सुरा इति शब्दः वर्तते, स्वाङ्गं न भवति। स्वाङ्गं नाम किम् इत्युक्ते अग्रे आयास्यति, अत्र उम्मूर्तिमत्स्वाङ्गम् इत्यारीत्या लक्षणम् आयाति। सुरा इति तत्र स्वाङ्गं न भवति, अस्वाङ्गं भवति, पूर्वपदञ्च वर्तते इति हेतोः अत्र विकल्पेन ङीष् कृते सति सुरापीति पक्षे ङीषभावेटापि सुरापीता। इदानीम् अत्र विग्रहवाक्यं कथं स्वीकृतम् इत्युक्ते न स्वाङ्गम् अस्वाङ्गं तत्र क्लेशः नास्ति। पूर्वञ्च तत्पदञ्च पूर्वपदम् अस्वाङ्गञ्च तत्पूर्वपदञ्च अस्वाङ्गपूर्वपदम् इति कर्मधारय द्वितय समासः कृतः। किमर्थं तद्रीत्या विग्रहः प्रदर्शितः इति चेत् एवं रीत्या विग्रहस्य प्रदर्शने प्रमाणं भवति स्वाङ्गाचोपसर्जनाद् असंयोगपदात् सूत्रस्थं भाष्यं। कथं तत्र एतत् प्रस्तावना कृता इति चेत् स्वाङ्गसमुदाय प्रतिषेधार्थम् उपसर्जनग्रहणं कर्तव्यम्
स्वांगाद्यथा स्यात् स्वांग समुदायान मा भूत कल्याण पाणिपादात् त्यावृते श्रूयते स्वांगाच्चोपसर्जनाद् असंयोगोपधात् इति सूत्रम् यथा चंद्रमुखी चंद्रमुखा सुकेशी सुकेश अवश्यं तत्र इदं सूत्रं प्रवर्तते विकल्पेन ङीष् प्रत्ययो भवति ङीषि सति चंद्रमुखी तदभावे चंद्रमुख सुकेशी सुकेश अत्र प्रश्नः कृतः स्वाङ्गसमुदायप्रतिषेधार्थं सूत्रे उपसर्जनग्रहणं कर्तव्यं स्वाङ्गात् यथा अयं ङीष् स्यात् स्वाङ्गसमुदायात् ङीष् मा भूत् यथा कल्याणपाणिपादा इति वर्तते अत्र पाणि स्वाङ्गं पाद इति स्वाङ्गम् एतावता द्वयोः स्वाङ्गयोः समुदायः यत्र वर्तते तत्रापि सूत्रेण ङीष् प्रत्ययः प्राप्नोति तद्वारणार्थं पुनः उपसर्जनग्रहणं कर्तव्यम् इति तदुपरि भोः क्रियमाणे उपसर्जनग्रहणे कस्मादेव अत्र न भवति उपसर्जनग्रहणं क्रियते इदानीं पाणी च पादौ च अनयोः सम एतेषां सह पाणिपादं कल्याणं पाणिपादं यस्याः सा पुनः अत्र सम्भवत्येव पाणिपाद उपसर्जनमेव भवति इति चेत् स्वाङ्गं हि एतत् उपसर्जनम् अत्र उपसर्जनग्रहणम् इति सूत्रे वर्तते स्वाङ्गं यदुपसर्जनम् इत्युक्ते पाणि उपसर्जनं भवेत् अथवा पाद इति भवेत् न स्वाङ्गसमुदायः स्वाङ्गग्रहणेन गृह्यते पाणिपाद इति समुदायस्तु स्वाङ्गग्रहणेन न गृह्यते इति हेतोः अत्र अवश्यं ङीष् प्रत्ययः प्राप्नोति तत्र दृष्टान्तः दत्तः यथा जनपदानां समुदायः जनपदः नैव भवति जनपदानां समुदायः इत्येव वक्तव्यं सर्वेषां जनपदानां समुदायं प्रदर्श्य जनपदोऽयम् इति वक्तुं न शक्यते अत एव काशिकोसल्लीय इति शब्दात् जनपदतदवध्योश्च इति सूत्रेण वुञ् प्रत्ययः न भवति यथा उदाहरणार्थम् आदर्श इति जनपदविशेषः लोके यः आदर्शः इति वर्तते सः नास्ति आदर्श इति कश्चन जनपदविशेषः तस्मात् जनपदतदवध्योश्च इति भवाद्यर्थे तत्र वुञ् प्रत्ययः क्रियते आदर्श वुञ् अकादेशे आदर्शक इति भवति एवं काशी शब्दात् वुञ् प्रत्ययः भवति कोसल शब्दात् वुञ् प्रत्ययः भवति किन्तु काशिकोसल इति जनपदसमुदायः यः वर्तते तस्मात् वुञ् प्रत्ययः न भवति यथा एतावता जनपदसमुदायः जनपदः यथा न भवति एवं स्वाङ्गसमुदायः स्वाङ्गं न भवति इति हेतोः अत्र दोषः प्राप्नोति इति प्रष्टुः आशयः तदनन्तरम् एतदपि नास्ति प्रयोजनम् अस्वाङ्गपूर्वापदादिति वर्तते तेन स्वाङ्गं विशेषयिष्यामः अस्वाङ्गपूर्वपदात् परं यत् स्वाङ्गं तदन्तबहुरेः इति यच्च अत्र अस्वाङ्गपूर्वपदात् परं स्वाङ्गं न तदन्तो बहुव्रीः यदन्तस्य बहुव्रीः न तदन्तस्वाङ्गपूर्वपदात् न तदन्तस्वाङ्गपूर्वपदात् परं स्वाङ्गं न च पूर्वस्मिन्नुपयोगे बहुव्रीः विशेषणं नेत्याह नाम एतदपि नास्ति प्रयोजनम् उपसर्गग्रहणं कर्तव्यम् इत्युक्तम् अस्वाङ्गपूर्वपदादिति वर्तते नाम अत्र भाष्यग्रन्थस्य पङ्क्तयः किमर्थं प्रदर्शिताः इत्युक्ते भाष्यग्रन्थेषु याः पङ्क्तयः सन्ति तासां पङ्क्तीनामेव अर्थः सङ्ग्रहेण नागेशोपाध्ये उक्तः इत्यर्थम् पूर्वपदविशेषणं तत् न स्वाङ्गम् अस्वाङ्गम् अत्र भाष्यकारैः उक्तं न स्वाङ्गम् अस्वाङ्गं पूर्वं पदं पूर्वपदम् अस्वाङ्गं पूर्वपदम् अस्वाङ्गपूर्वपदं तस्मात् अस्वाङ्गपूर्वपदादिति एवञ्च एताः पङ्क्तयः एव शेखरेऽपि सन्ति यद्येवं पूर्वस्मिन् योगे बहुव्रीहिरविशेषतो भवति इति चेत् बहुव्रीहिश्च विशेषतः कथं क्तात् इति वर्तते तेन बहुव्रीहिं विशेषयिष्यामः अस्वाङ्गात् पूर्वपदात् परं यत् क्तान्तं ददन्तात् बहुव्रीहिरिति अनया रीत्या कल्याणपाणिपादा इत्यादि तत्र यथा
वारितः वर्तते एवम् अत्रापि दोषः वार्यते प्रकृत उदाहरणेऽपि इति तदेव उक्तम् एतद्भाष्यार्थैव शेखरकारेः अत्र सङ्ग्रहेण उक्तः स्वाङ्गसमुदायः न स्वाङ्गं यथा पाणिपादं पाणिः स्वाङ्गं भवति पादः स्वाङ्गं भवति समुदायस्तु नास्ति अत्र कर्मधारे आश्रयणेन करमुख इति स्वाङ्गसमुदायः भवति अत्र न कर इति हस्तवाची अत्र स्वाङ्गं भवति मुखं स्वाङ्गं भवति किन्तु करमुख इति तु स्वाङ्गं न भवति इति हेतोः न स्वाङ्गमिति न ततः ङीष् इति अत्र शेखरकाराः जातिपूर्वादितिः सम्बध्यते अन्यथा बहुनयादीनाम् अस्वाङ्गत्वेन विकल्पस्य तत्पूर्वके दुर्वारत्वात् तदाह नित्ये प्राप्ते वस्त्रच्छन्नेति बहुरीहित्वात् पूर्वपदप्रकृति स्वरे शेषनिघातेन अन्तोदात्तोयम् अनुदात्तान्तोयम् पुत्रादिनी इत्यादौ सुप्यजातौ इति निनिदर्शनेन आकृतिग्रहणत्वाद्यभावेन च पुत्रशब्दस्य जातिवचनत्वाभावेपि पुत्रहति इत्यादौ गौरवादिगेश् इति बोध्यम् अस्वाङ्गादित्येव सिद्धे पूर्वपदग्रहण स्पष्टार्थं किञ्च तदभावे अस्वाङ्गादिति प्राधान्यात् बहुव्रीहिविशेषणं स्यात् इति अत्र एतासां पङ्क्तीनाम् अर्थः अनायासेन ज्ञातुं शक्यते बहुव्रीहेश्चान्तो दात्तात् जातिपूर्वादिति वक्तव्यम् इति पूर्वमुक्तं तत्र तेन बहुकृता अकृता सुकृता इत्यादौ न ङीष् वस्तुतः बहुकृता बहुव्रीहिर्वर्तते क्तान्तं वर्तते अदन्तं वर्तते बहुकृत अकृत सुकृत सर्वत्र ङीष् प्रत्ययः प्राप्तः किन्तु वार्तिकारे किमुक्तं जातिपूर्वादि वक्तव्यं जातिवाचकः शब्दः यत्र पूर्वं वर्तते तत्र यथा ऊरु जातिवाचकः शब्दः ऊरु भिन्न तस्मात् भवति अत्र तु बहु अथवा नै अथवा सु इति जातिवाचकत्वम् एतेषां नास्ति इति हेतुः ङीष् न भवति इति तद्वार्तिकं नाम बहुव्रीहेश्चान्तोदात्तात् सूत्रे यद्वार्तिकं पठितं तद्वार्तिकं प्रकृत अस्वाङ्गपूर्वपदाद्वा इत्यत्रापि सम्बध्यते अन्यथा तदुदाहरणेषु अनेन ङीष् आपत्तिः तेन सूत्रेण न प्राप्नोति अनेन सूत्रेण ङीष् करीतां कुत्र बहुकृता कृता सुकृता ततः तस्मिन् सूत्रे यथा वार्तिकं प्रवर्तते अत्रापि तद्वर्तते हेतोः ङीष् न भवति इति इदानीं प्रश्नः पुत्रहति इति शब्दः ङीष् प्रत्ययस्य सम्भवः अत्र नास्ति किन्तु लोके पुत्रः दृश्यते कथं प्रश्नः इत्युक्ते पुत्रशब्दः जातिवाचको नास्ति अतः जातेरस्त्री विषयादयोपधानसूत्रेण ङीष् प्रत्ययः कर्तुं न शक्यते भवतु सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रं वर्तते पुत्रादिनी इति नाम सुपि अजातौ णिनिः भवति नाम जाति भिन्ने सुबन्ते उपपदे सति धातोः णिनि प्रत्ययः भवति इत्यर्थः यथा शीतभोजी उष्णभोजी इति कौमुद्याम् उदाहरणं पुत्रादिनी इत्यत्र अनेन सूत्रेण शीतशब्दः न जातिवाचकः उष्णशब्दः न जातिवाचकः अतः अजातिवाचकं पदं पूर्वं वर्तते इति हेतोः तत्र णिनि प्रत्ययः प्रवृत्तः पुत्रशब्दः यः वर्तते अत्रापि णिनि प्रत्ययः कृतः पुत्रादिनी इति नाम अनेन किं ज्ञायते अजातिवाचकं नाम जातिवाचकम् इदं न भवति पुत्र इति प्रातिपदिके हेतोः सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रानुसारेण तत्र णिनि प्रत्ययः कृतः अनेन किं ज्ञायते पुत्रशब्दः जातिवाचको नास्ति इति अनन्तरं जातिपूर्वादिति वक्तव्यम् इत्युक्त्या एतावता ङीष् न स्यात् जातिवाचकं पूर्वपदं यत्र वर्तते यथा ऊरु पुनः तत्रैव गन्तव्यम् इदं तु सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रानुसारेण पुत्रादिनी इत्यत्र जातिभिन्नत्वं पुत्रशब्दम् आदाय नाम जातिभिन्नवाचकत्वं नाम अजातिवाचकम् आदाय तत्र णिनि प्रत्ययः प्रवृत्तः तथा च जातिवाचकत्वं पूर्वपदं नास्ति पुत्रहत इत्यत्र कथं ङीष् प्रत्ययः पुत्रहति इति लोके प्रयोगः वर्तते भवतु
जातेरस्त्री इति सूत्रेण ङीष् प्रत्ययः भवति इति वदामः इत्युक्ते का नाम जातिः इत्युक्ते आकृतिग्रहणा जातिः लिङ्गानां च नसर्भाक् सकृदाख्या निग्राह्य इत्येवं रीत्या तत्र एकन्निमित्तमाश्रित आकृतिग्रहणा जातिः इति। किन्तु तल्लक्षणानुसारमपि पुत्रशब्दः जातिवाचको नास्ति। अतः पुत्रहति इत्यत्र द्वेधा सम्भवः अस्ति। कथम् इत्युक्ते जातेरस्त्री इति सूत्रेण वा वक्तव्यं, नो चेत् प्रकृतसूत्रेण वा वक्तव्यं, किन्तु अत्र जातिवाचकत्वं नास्ति इति हेतोः कथं पुत्रहति ये समाधानम् उच्यते भवदुक्तं सत्यं। पुत्रहति इत्यत्र प्रकृतसूत्रेण वा नो चेत् जातेरस्त्री इत्यादि सूत्रेण ङीष् प्रत्ययः न, किन्तु गौरादिगणे अयं शब्दः पठिते इति हेतोः षित् गौरादिभ्यः सूत्रेण ङीष् प्रत्ययः तत्र प्रवर्तते। एवं स्थिते अत्र सूत्रे पूर्वपदग्रहणं स्पष्टार्थम् अस्वाङ्गाद्वा तावतालं नाम तत्पूर्वपदमेव भवति इति हेतोः पूर्वपदग्रहणं स्पष्टार्थम्। अनया रीत्या अस्मिन् पाठे क्रीतात् करणपूर्वात् सूत्रार्थः विचारितः। तत्र गतिकारकोपदानां कृद्भिः सह समासन् प्रागसुत्पत्तिः नियमस्य अनित्यत्वं नागेशोपाध्येः निराकृतम्। अनन्तरं क्तादल्पाख्यायाम् इति सूत्रव्याख्यावसरे कृद्ग्रहणपरिभाषा प्रस्तुता। ततः बहुव्रीहेश्चान्तोदात्तात् जातिपूर्वा इति सूत्रव्याख्यावसरे अत्र जातिपूर्वा इति वक्तव्यं पाणिगृहीति भार्यायां वार्तिकद्वयं व्याख्यातं। ततः अस्वाङ्गपूर्वपदाद्वा इति वार्तिकव्याख्यावसरे स्वाङ्गसमुदायः न स्वाङ्गं भवति इति निरूपितं। तदवसरे स्वाङ्गाचोपसर्जना रसयोपधारसूत्रस्थं भाष्यं प्रमाणत्वेन दर्शितं। नाम स्वाङ्गसमुदायः स्वाङ्गं न भवति इत्यत्र तत्सूत्रस्थं भाष्यं प्रमाणत्वेन दर्शितं। पुत्रहति इत्यत्र जातिनिमित्तत्वेन आदाय ङीष् प्रत्ययः, किन्तु गौरादिगणे पाठात् ङीष् प्रत्ययः इत्येवं रीत्या अस्मिन् पाठे सूत्रचतुष्टयस्य विचारः सम्पन्नः इति शम्।